नमस्कारः। वंदे संस्कृतमातरम्। मम नाम दिनेश कामतः। अहं संस्कृतभारत्याः अखिलभारतसङ्घटनमन्त्री अस्मि। मम केन्द्रं देहली। सम्पूर्णदेशे विदेशेषु अपि मम प्रचारः संस्कृतभारती कार्यनिमित्तं भवति। आन्ध्रप्रदेशस्य संस्कृतभारत्याः पक्षतया व्याख्यानमाला चलति। व्याख्यानमालायां प्रतिदिनम् एकं विषयं स्वीकृत्य व्याख्यानं चलति। अद्य संस्कृतक्षेत्रे संघटनम् इति विषयं स्वीकृत्य व्याख्यानं। संघटनम् इत्युक्ते अन्यक्षेत्रेषु संघटनं नावश्यकं वा? उदाहरणार्थं वयं मनुष्याः, अस्माकं शरीरमस्ति। अस्माकं शरीरे विभिन्न अङ्गानि सन्ति। एकैक अङ्गमपि एकैकप्रकारकं। तत्र हस्तः एकप्रकारकः, हस्तः उपरि अस्ति, पादः अधः अस्ति। हस्ते 5 अङ्गुल्यः सन्ति। तत्र अङ्गुष्ठं भिन्नप्रकारकं, तर्जनी भिन्नप्रकारिका, मध्यमा तस्य आकारः भिन्नः, अनामिका तु अनामिका एव। तत्र अङ्गुल्यकं स्थाप्यते। कनिष्ठिका अस्ति, सा कनिष्ठा। अङ्गुली अपि एकैकप्रकारिका। एकैकस्यापि अङ्गुल्याः कार्यं भिन्नमेव। पादे अपि 5 अङ्गुल्यः सन्ति, तत्रापि पुनः भिन्नप्रकाराः सन्ति। इत्युक्ते पादः भिन्नप्रकारकः, हस्तः भिन्नप्रकारकः, मुखं भिन्नप्रकारकं, नेत्रं, कर्णः, एवम् एकैकमपि दन्ताः भिन्नप्रकारकाः। शरीरे विभिन्न अङ्गानि, किन्तु अङ्गेषु आकारे, वर्णे, कार्ये विभिन्नता भवति चेदपि सर्व अङ्गानां संघटनं दृश्यते। शरीरे विभिन्न अङ्गानि, शरीरस्य विभिन्न अङ्गानि, तेषां कार्यानुगुणं, तेषां कौशलानुगुणं भिन्नं भिन्नं, किन्तु अन्तःसत्त्वं, जीवरसः तु समानः। सम्पूर्णनरमण्डलं नखशिखान्त सर्वत्र समानं कार्यं करोति। तथा अस्ति चेदेव शरीरं जीवति। नो चेत् एकैक अङ्गस्य अपि अहं भिन्नः इति भवति चेत् भिन्नताकारणेन खण्डनं भविष्यति। तत्र न पादः अहम् अधः अस्मि, किमर्थं मम कार्यं करणीयम् इति पादः कार्यं न करोति चेत् सम्पूर्णशरीरम् अग्रे न चलति। हस्तः कार्यं न करोति चेत् शरीरस्य बहूनि कार्याणि स्थगितानि भवन्ति। नेत्रं यद्यपि लघु, किन्तु नेत्रं स्वकार्यं सम्यक् न करोति चेत् सम्पूर्णशरीरं किमपि द्रष्टुं न शक्नोति। कर्णः न शृणोति चेत् शब्दमेव श्रोतुं न शक्नोति। अग्रे वाहनम् आगच्छति, पृष्ठतः वाहनम् आगच्छति, यदि कर्णः कार्यं न करोति घट्टनं तु सम्पूर्णशरीराय भवति। इदानीम् अहं मार्गे गच्छन् अस्मि, कोऽपि मां पृष्ठतः ताडितवान् इति चिन्तयतु। ताडितवान् तु मम पृष्ठाय ताडितवान्, मम सम्बन्धः नास्ति इति मस्तिष्कः चिन्तयति वा? अनुक्षणं ग्रीवा भ्रमणं करोति।
नेत्रं पश्यति, पादः यः ताडितवान् अस्ति तस्यां दिशि शरीरं नयति, धावति, वामहस्तः गत्वा तस्य ग्रहणं करोति, दक्षिणहस्तः निर्दाक्षिण्यं ताडयति। न सः आगत्य केवलं मम पृष्ठं ताडितवान् इति अन्य अङ्गानि न चिन्तयन्ति, सः मां किमर्थं ताडितवान् इत्येव प्रत्येक अङ्गे अपि तादृशी सतर्कता, तादृशः भावः सः एव अङ्गाङ्गी भावः। सः अङ्गाङ्गी भावः सङ्घटनभावः। यत्र कुत्रापि वयं पश्यामः, सङ्घटनमस्ति चेत् सर्वं चलति। अस्माकं परितः वृक्षाः सन्ति, वृक्षे पश्यन्तु, बृहत् वटवृक्षः अस्ति। यदा वटवृक्षः लघुबीजरूपेण आसीत्, न्यग्रोधबीजं सूक्ष्मतमं लघु सम्यक् द्रष्टुमपि न शक्नुमः, किन्तु बीजे सङ्घटनभावः अस्ति। बीजं चिन्तयति, बीजे जीवः अस्ति, तद्बीजं चिन्तयति, मम इदानीं वर्धनीयं, मयि बृहत् वटवृक्षः अस्ति, तदर्थं मया वृक्षेण भवितव्यम् इति तीव्र इच्छा। तदर्थं यद् भूमौ पतितं बीजं कोऽपि तस्य वपनमपि न करोति, किन्तु बीजे तादृश जीवः अस्ति, तादृश सङ्घटनभावः अस्ति। तत्र सः अधः लघु सूक्ष्म तन्तु मूलम् अधः प्रेषयति, बीजम् अंकुरितं भवति, लघु अंकुरः उपरि आगच्छति, मन्दं मन्दं सः एव तत्रैव यद् आर्द्रता अस्ति, या आर्द्रता तां स्वीकरोति, सत्वं स्वीकरोति, उपरि ददाति, उपरि उपरि नयति। पश्यतु, गुरुत्वाकर्षणम् अधः, किन्तु अन्तः सः भावः, तीव्रता तद् उपरि प्रेषयति, तस्य अंकुरम् उपरि प्रेषयति। अंकुरः अग्रे लघु सस्यं भवति, सः एव अग्रे काण्डः भवति, शाखोपशाखा भवति, तत्र पर्णानि भवन्ति, इतोपि तत्र पुष्पाणि भवन्ति, पुष्पाणाम् अग्रे तत्र फलानि भवन्ति, फलानि पक्वानि भवन्ति, पतन्ति, ततः विभिन्न माध्यमेन बीजानि अन्यत्र गच्छन्ति। मन्दं मन्दं शाखा उपशाखा एवं वर्धमाना अस्ति। मूलम् अधः यद्गतं, प्रारम्भे तु लघु अत्यन्तं सूक्ष्मं, किन्तु इदानीं पश्यामः अग्रे अधः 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 गभीरतया अधः गच्छति, बहिः न दृश्यते, तथापि तस्य कार्यमस्ति। वृक्षः उपरि अस्ति, समस्या कापि नास्ति, न न न, अधः मूलं यावत् पर्यन्तं कार्यं न करोति, वृक्षः उपरि स्थातुं न शक्नोति। एकवारं बेङ्गळूरु महानगरे वर्षाकालः अपि न, औष्ण्यकाले एकवृक्षः द्रष्टुं बहु समीचीनः, बृहत् वृक्षः, तत्र पर्णानि अपि हरितपर्णानि एव आसन्, काण्डः, शाखा उपशाखा सर्वमपि आसीत्, किन्तु एकाएकी वृक्षः पतितः, बृहत् वृक्षः, 6 कार्यानानि गतानि तस्य अधः, प्रायः 20 जनाः मृताः। वर्षाकाले न, अथवा किमपि चण्डमारुतम् आसीत्, तदपि किमपि नास्ति, किन्तु वृक्षः पतितः। तत् किमर्थं पतितः इति तस्य विचारणं, जांच अभवत्। तदर्थम् एक कमिटी, फारेस्ट डिपार्ट्मेंट तः एक IAS अधिकारी प्रमुखः 1 सप्ताहं यावत्
तस्य जांच सर्वं कृत्वा अन्ते तस्य वृत्तम् आगतं, रिपोर्ट् आगतं। किम् इत्युक्ते वृक्षे मूलानि यानि आसन्, कीटाः मूलानि खादितवन्तः इति। खादितवन्तः, किन्तु तस्य अवगमनम् उपरि न भवति स्म। इत्युक्ते द्रष्टुं यद्यपि अधः अस्ति मूलं, किन्तु मूलस्य कार्यमपि अत्यन्तं महत्त्वभूतं। केवलम् उपरि काण्डः, शाखा, उपशाखा, तत्र पुष्पाणि, फलानि, एतत् सर्वं स्यात्, किन्तु आधारः मूलः इति अस्ति। किन्तु केवलं मूलम् अस्ति, उपरि काण्डः अपि नास्ति। तादृशमपि कुत्रचित् वृक्षाणि कर्तयन्ति, केवलं मूलम् अस्ति, किमपि न भविष्यति, अन्ते मृतमेव भविष्यति, मृतः भविष्यति वृक्षः। वृक्षः अपि एकं सङ्घटनं। मनुष्यः यथा सङ्घटनं, वृक्षः अपि सङ्घटनं। तावदेव न, जनाः, विभिन्नजनाः, एकं गृहमस्ति, गृहे एकः पतिः अस्ति, पत्नी अस्ति। पतिः तस्मिन्नेव गृहे जन्म प्राप्तवान्। पत्नी अन्यस्मात् गृहात् विवाहानन्तरम् अत्र आगता सा, तेन सह विवाहः जातः। तस्याः प्रकृतिः भिन्ना, तस्याः परम्परा भिन्ना, किन्तु सा अत्र आगता। वयः भिन्नः, मध्ये 6 वर्षाणाम् अन्तरम् अस्ति, विभिन्न स्वभावः, किन्तु अत्र आगत्य सा अस्मिन् कुटुम्बे समरसा भवति। प्रारम्भे तु रुदन्ती एव भवति, स्वमातृगृहस्य एव चिन्तनं, किन्तु अत्र आगमनानन्तरम् एकदिनानन्तरं पृच्छतु, एकदिनपूर्वं पृच्छति चेत् भवत्याः गृहं कुत्र इति पृच्छति चेत् सा किं वदति स्म, अद्य तस्याः विवाहः जातः। अनन्तरम् अनुक्षणं पृच्छतु, भगिनी इदानीं भवत्याः गृहं कुत्र इति पृच्छतु। सा वदति यत्र परिचिताः एव न सन्ति, किन्तु मम गृहम् एतत् इति वदति। अत्र कस्यापि स्वभावं न जानाति, एतेषां रुचिः, खाद्यस्य खादनस्य रुचिः किं न जानाति सा, कस्य स्वभावः कः न जानाति, किन्तु सा कथम् अत्र प्रारम्भे तु रोदनं भवति, दुःखं भवति, सर्वं भवति, तथापि चिन्तयति एषः मम जनः, मम पतिः इति चिन्तयति। एषः मम श्वशुरः, एषा मम श्वश्रू, एषा मम ननन्दा इत्यादि सर्वैः सह सम्बन्धं कल्पयति। पूर्वदिनपर्यन्तम् एषः सम्बन्धः नासीत्, किन्तु कुटुम्बप्रवेशानन्तरं तस्मात् क्षणात् एव तस्याः सम्बन्धः उपस्थापितः भवति। तदर्थं त्रिकरणपूर्वकं कायेन वाचा मनसा अहम् अस्य गृहस्य अस्मि, एते मम जनाः, ममत्वम्, एतद् ममत्वं कुटुम्बं निर्माति। कुटुम्बे अनन्तरं पुत्राः जाताः इति चिन्तयतु, पुत्रद्वयम्, एका पुत्री जाता इति चिन्तयतु। इदानीं गृहे 5 जनाः एते, अनन्तरं पत्युः पिता अस्ति, माता अस्ति। इदानीं शिशूनां कृते पितामहः, पितामही, पत्युः भ्रातृद्वयमस्ति, ते अपि मम, ननन्दा एका, तस्याः विवाहः जातः। इदानीं मम गृहे कति जनाः सन्ति, एते सर्वे मम। एकैकस्य अपि आयुः भिन्नः, स्वभावः भिन्नः, शिक्षणं भिन्नं, वर्णः भिन्नः, रूपः भिन्नः। एकः यथा अस्ति तथा द्वितीयः नास्ति। एकः यद् वर्णम् इच्छति, द्वितीयः तं वर्णं न इच्छति।
इत्युक्ते एकैकस्यापि एकैकप्रकारः, तथापि सर्वे समञ्जनेन सामरस्येन वयं सर्वे एतस्य कुटुम्बस्य जनाः। तत्र पितुः एकं पात्रमस्ति। कुटुम्बस्य कस्य गृहम् इति पृच्छति चेत् तस्य इति वदन्ति। तस्य एकं महत्वभूतं पात्रं। मातुः अतिविशिष्टं पात्रं, किन्तु कस्य गृहम् इति कोऽपि पृच्छति चेत् तस्याः नाम न आगच्छति। तत्र फलकं न स्थापयन्ति। तस्याः गृहे फलकं तस्याः गृहम् इति फलकं न स्थापयन्ति। पितुः एव नाम। पुत्रः अस्ति, ज्येष्ठपुत्रः, सः किमपि करोति, सः IIT मध्ये पठन् अस्ति इति चिन्तयतु, मेरिट् गोल्ड् मेडलिस्ट्, किन्तु तस्यापि नाम न भवति। सः पुत्रः तावदेव। पिता सामान्य कार्यं करोति। सामान्य कुत्रचित् एक लघु आपणं चालयति इति चिन्तयतु। एषः पुत्रः IIT मध्ये पठेत्, किन्तु एतस्य पुत्रः इति एव वदन्ति तम्। इत्युक्ते गृहे सर्वेषां स्वभावः, प्रकारः, वर्णः इत्यादि सर्वं भिन्नं, किन्तु मम गृहम् इति भावः सर्वेषां। माता तु प्रातरारभ्य रात्रपर्यन्तं सर्वप्रथमं सा एव उत्तिष्ठति। सर्वेषां हितचिन्तनं करोति, सर्वेषां कृते भोजनं निर्माति, सर्वेषां कृते अहं निर्मितवती, बहु श्रमं कृतवती, प्रातः अपि शीघ्रम् उत्थितवती, तदर्थं प्रथमम् अहमेव खादामि इति माता कदापि चिन्तयति वा? कुत्रापि अपवादः अपि नास्ति। अहं तु सहस्र गृहेभ्यः गतवान् अस्मि। 46 वर्षेभ्यः अहं सङ्घप्रचारकः। गृहेषु एव भोजनम् अविवाहितः, मम एकं गृहम् इति नास्ति, किन्तु सहस्र गृहसदस्याः अहम् अस्मि। अहं पश्यामि तत्र माता कथं सा कार्यं करोति। सर्वेभ्यः अतिथिरूपेण अहं गतवान् अस्मि, किन्तु मां सा पुत्रः इति चिन्तयति प्रीत्या। मम हितं प्रधानम् इति यत्किमपि निर्मितं तत्र उत्तमतमं मम कृते परिवेशयति। अहं बहिस्तात् गतवान् अस्मि, किन्तु मम कृते परिवेशयति। इत्युक्ते मातुः एतादृशी दृष्टिः भवति। कुटुम्बस्य एषा विशेषता। रात्रौ सर्वेभ्यः परिवेश्य यद् शिष्टम् अस्ति तद् खादति, अनन्तरं पात्राणि प्रक्षाल्य अनन्तरं शयनं करोति। अंगांगी भावः शरीरे यथा अस्ति, सः एव भावः कुटुम्बे अस्ति। कुटुम्बम् इति संघटनं कीदृशम् इत्युक्ते आदर्शभूत संघटनं कुटुम्बम्। अस्माकं ग्रन्थाः, अस्माकं शास्त्राणि वदन्ति तु अयं निजः परो वेति गणना लघुचेतसाम् उदारचरितानां तु वसुधैव कुटुम्बकम्। संपूर्ण वसुधा एव संपूर्ण विश्वम् एकं कुटुम्बम्। इत्युक्ते संपूर्ण संघटित विश्वं वयं पश्यामः। तदर्थमेव भारते एतादृशः विचारः संस्कृते आगतः, प्रदीपयेम जगत्सर्वं सर्वे भवन्तु सुखिनः। केवलं वयं भवन्तु सुखिनः, कुटुम्बं भवतु सुखिनः कुत्रापि नास्ति। ब्राह्मणाः भवन्तु सुखिनः, हरिजनाः भवन्तु सुखिनः नास्ति। न वयं हिंदी जनाः भवन्तु सुखिनः इति हिंदी जनाः कदापि चिन्तयन्ति वा? गुजराती गुर्जर जनाः सुखिनः, तमिळ् जनाः सुखिनः, न ते असुखिनः दुःखिनः भवन्तु, किमपि नास्ति। सर्वे इति तत्र केवलं भारतीयाः न, संपूर्ण विश्वस्य जनाः मम जनाः इति भावः। कुटुम्बस्य संघटनस्य एक आदर्शभूतरूपस्य कल्पनां वयं कृतवन्तः। केवलं कृतवन्तः न,
तथा वयं जीवितवन्तः। संस्कृतक्षेत्रे संस्कृतवाङ्मये सङ्घटनस्य स्वरूपम् एतादृशं। तदर्थमेव अत्र वेदमन्त्रेषु संगच्छध्वं संवदध्वं संवो मनांसि जानताम् देवाभागं यथा पूर्वे संजानाना उपासते समानो मंत्रः समितिः समानी समानं मंत्रमभिमन्त्रयेवः समानेन वो हविषाद्योमि समानं मनः सह चित्तमेषाम् समानं मंत्रमभिमन्त्रयेवः समानेन वो हविषा जुहोमि समानीव आकूतिः समाना हृदयानिमः समानमस्तु वो मनो यथावत्सु सहासति। एतादृश विचारः अस्माकम् आसीत् इति कारणेन एतादृशं संघटनम् अस्माकं जातम् इति कारणेन वयं किं न साधितवन्तः। विश्वस्य श्रेष्ठतमराष्ट्रं वयम् आस्म। श्रेष्ठतमराष्ट्रम् इत्युक्ते अभ्युदयः निःश्रेयस् भौतिक प्रगतिः तथा आध्यात्मिक विकासः एतद्द्वयमपि। इह क्षेत्रे अभ्युदयः परक्षेत्रे अस्माकं निःश्रेयस् एतादृशं द्वयमपि वयं साधितवन्तः इति कारणेन भारतं ऋषिमुनीनां राष्ट्रं विश्वहितचिन्तकानां राष्ट्रम् इति एकत्र भौतिक विकसितराष्ट्रम् इति कारणेन भारतस्य उपरि वयं पश्यामः अत्र वाणिज्यार्थं जनाः आगतवन्तः। किमर्थं? तादृश वस्तूनि अत्र मिलन्ति, तादृश वस्त्राणि मिलन्ति, ढाका मल्मल् तादृश वस्त्राणि अत्र मिलन्ति, तादृश वस्तूनि मिलन्ति। कर्णाटके इदानीं हम्पी इति स्थानमस्ति यत्र विजयनगर साम्राज्यम् आसीत्। बहु पूर्वतनं न, केवलं 500 वर्षपूर्वतनं, किन्तु तत्र विजयनगर साम्राज्ये एतादृशं वैभवम् आसीत् इति बहिस्तात् ये केपि आगतवन्तः प्रवासीरूपेण ते सर्वे लिखितवन्तः। भारतस्य शिक्षापद्धतिः तादृशी आसीत् इत्युक्ते अत्र विश्वविद्यालयाः, नालन्दा तक्षशिला तु सर्वे जानन्ति, विक्रमशिला, काशी विश्वविद्यालयः, कुण्डिनपुरम् इति विश्वविद्यालयः यत्र केवलं शारीरिकशिक्षणस्य एकः विश्वविद्यालयः। कल्पनां करोतु, इदानीं प्रायः 800-900 वर्षपूर्वं केवलं महिला शिक्षायाः एकः विश्वविद्यालयः श्रीवल्लभी इति गुजराते, केवलं महिला शिक्षा। अमेरिका देशे 100 वर्षपूर्वं महिला शिक्षा कुत्र आसीत्? इंग्लैंड देशे 100 वर्षपूर्वं महिला शिक्षा कुत्र आसीत्? किन्तु भारते महिलानां कृते विश्वविद्यालयः 100 वर्षाणां पूर्वम्। अत्र शिक्षा केवलं भारतीयानां कृते न, विश्वस्य विभिन्नदेशेभ्यः अत्र आगच्छन्ति स्म। ते यद्यद् लिखितवन्तः इतिहासस्य पृष्ठानि तानि, भारतस्य विश्वविद्यालयाः कीदृशाः इति। स्वं स्वं चरित्रं शिक्षेरन् पृथिव्यां सर्वमानवाः एतद्देशप्रसूतस्य सकाशादग्रजन्मनः इत्युक्ते अस्मिन् देशे ये पठितवन्तः विश्वस्य जनेभ्यः ते शिक्षणं दत्तवन्तः। अस्माकं भारतीयाः, अस्माकं संघटनं तादृशम् आसीत् इति कारणेन, यद्यपि भारते राजानः भिन्न राजानः, राज्यानि पृथक् एव, किन्तु राष्ट्रम् एकं, संस्कृतिः एका। संस्कृतिः यथा वयं पश्यामः,
अत्र पुण्यक्षेत्राणि समानानि। यः कोऽपि भारतीयः भवति तस्य जीवने इदानीमपि धर्मश्रद्धा न्यूना जाता इति वदन्ति, तदा अपि अहं वदन्नस्मि, काशी रामेश्वर यात्रा जीवने करणीया। कोटि जनानाम् आस्था, गंगाजलं पवित्रम् इति भावः। किं कुत्रापि तमिळ्नाडु मध्ये गंगा कुत्र प्रवहति, किन्तु गंगा इति गंगांब इति तमिळ्नाडु मध्ये गृहेषु नामानि भवन्ति। गंगा इति नाम भवति। रामः कुत्र जन्म प्राप्तवान्? अयोध्यायां। किन्तु संपूर्ण देशे रामः इति दृश्यते। रामः इत्युक्ते रामप्प, रामण्ण, रामेगौड, रामचन्द्रन् केरळे, तमिळ्नाडु रामचन्द्रन् केरळे, रामन्, रामभाऊ गुजराते, रामभाई महाराष्ट्रे, राम प्रसाद बिहारे, राम सिंह पंजाबे, संपूर्ण देशे रामः। यथा राम मनोहर लोहिया उक्तवान्, सः तु समाजवादी आसीत्, किन्तु सः उक्तवान् रामः उत्तरं दक्षिणेन सह योजितवान्। रामायणं संपूर्ण देशस्य संघटनं वदति। रामः औत्तराहः इति न वदति। रामायणं दर्शयति। रामः यदा दक्षिणं प्रति आगतवान्, वानराः, अहं चिन्तयामि सामान्य मनुष्यः तस्य स्वभावः वानरस्वभावः, चञ्चलमनस्कः। तदर्थं वानररूपेण रामस्य कथाम् उक्तवन्तः, वानररूपेण दर्शितवन्तः जनान्। तादृश चञ्चलमनस्कान् जनान् योजयित्वा वानरसैन्यं निर्मितवान्। किमर्थम् इत्युक्ते धर्मरक्षणार्थं। तदर्थं लङ्कां प्रति तत्रापि कथं प्रतिपदे वयं पश्यामः संघटनं कथं निर्मितवन्तः इति। रामसेतु निर्माणस्य कथा, वानरसैन्य निर्माणस्य कथा। तत्र दुष्टः रावणः, तस्य दशकण्ठः दर्शितः। सामान्यतया दुष्टशक्तिः तथा एव दृश्यते। रावणरथी विरथ रघुराम इति रामायणस्य एकवाक्यं। रावणः रथी, दुष्टजनानां हस्ते साधनानि भवन्ति, किन्तु विरथ रघुराम, शिष्टशक्तिः तत्र तेषां हस्ते किमपि नास्ति, किन्तु जनाः भवन्ति। जनसङ्घटनद्वारा संघे शक्तिः कलौ युगे इति यद्वदन्ति, कलौ युगे इति वयम् उक्तवन्तः, किन्तु संघे शक्तिः त्रेतायुगे अपि द्वापरयुगे अपि तत्र वयं शृण्मः खलु। तत्र किं कोऽपि शत्रुः आगच्छति चेत् अस्माकं वंशस्य विरुद्धं वयं 5,100 भवन्तः कौरवाः पृथक् न, वयं पाण्डवाः पृथक् न, वयं 5,100 मिलित्वा वयं भावः संघटनस्य एतत् स्वरूपम्। पाण्डवाः, पञ्चपाण्डवाः, एकैकस्य स्वभावः, एकैकस्य आयुधम्। इदानीं भीमस्य हस्ते ते धनुस् न दत्तवन्तः। भीमस्य हस्ते तस्य रेंज बहु नास्ति, किन्तु गदां दत्तवन्तः। किमर्थम् इत्युक्ते सः सम्यक् तेन ताडयितुं शक्नोति, किन्तु लक्ष्यं प्रति लक्ष्यभेदनं करणीयं चेत् अर्जुनः इत्युक्ते विभिन्नस्वभावस्य अर्जुनस्य रजोगुणः, धर्मरायस्य सत्त्वगुणः, एकैकस्यापि, किन्तु 5 जनाः मिलित्वा संघटनं। संस्कृतक्षेत्रे वयं पश्यामः, संस्कृतवाङ्मये संघटनस्य स्वरूपम् एवं
व्यक्तीभूतम् अस्ति तद् जीवने वयं पश्यामः 12 ज्योतिर्लिङ्गम् इति। एकं गुजराते अस्ति, एकं श्रीशैले मल्लिकार्जुनं तु पश्चिमदिश्याम् अस्ति, उज्जयिनी मध्यभारते अस्ति, केदारः तु सम्पूर्णम् उत्तरे हिमालये अस्ति, रामेश्वरं तु समुद्रतटे अस्ति। एकैकलिङ्गमपि एकैकत्र अस्ति, किन्तु 12 ज्योतिर्लिङ्ग दर्शनेन भारतम् एकं वयं संघटिताः। अस्माकं विभिन्नभाषाः, अस्माकं विभिन्न आहारपद्धतिः, यत्किमपि वा भवतु वयम् एकः। एवं 52 शक्तिपीठानि, एवं अस्माकं नदयः वयं पश्यामः। गंगे च यमुने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेस्मिन् सन्निधिं कुरु इत्युक्ते संघटनस्य महत्त्वम्। आसेतु हिमाचलं वाङ्मये कतिवारं न आगतं संघटनं। हिमालयात् समारभ्य यावदिन्दु सरोवरं तं देवनिर्मितं देशं हिन्दुस्थानं प्रचक्षते इत्यादि वयं पश्यामः। भारतम् एतादृशं संघटितराष्ट्रम् आसीत् इति कारणेन भारतस्य वैभवम्, भारतस्य सम्पूर्णजीवनस्य वाहिका, भारतस्य संस्काराणां वाहिका, संस्कृतेः वाहिका संस्कृतं। तद् अस्माकं वाङ्मये सर्वत्र दृश्यते। शिवः कैलासपर्वते अस्ति, पार्वती कन्याकुमारी तु दक्षिणसमुद्रतटे अस्ति, शिवतः पार्वती पर्यन्तं। कृष्णः पूर्वे जन्म प्राप्तवान् मथुरा, पूर्वी उत्तरप्रदेशे। तत्र उत्तरप्रदेशस्य पश्चिमभागे, भारतस्य पश्चिमभागे, पश्चिम उत्तरप्रदेशे सः मथुरायां जन्म प्राप्तवान्। तस्य देहोत्सर्गः तु द्वारिका मध्ये जातः। कृष्णः पूर्वं पश्चिमेन सह योजितवान् सम्पूर्ण देशे। रामः कृष्णः सिख पंच जनानां पांच प्यारे देशे विभिन्न स्थानेषु, किन्तु ते सर्वे सनातन धर्मस्य रक्षणार्थं शिष्यत्वं स्वीकृतवन्तः। एवं संस्कृते एतत् सर्वमपि अस्ति अस्माकं वाङ्मये। संस्कृतं भारतस्य माध्यमभाषा, भारतस्य संस्काराणां भाषा, सांस्कृतिकी भाषा, भारतस्य राजभाषा, भारतस्य न्यायस्य भाषा, विधि, अस्माकं स्मृतीनां भाषा। एवं सम्पूर्ण भारतस्य सत्वं संस्कृतं। स्वामी विवेकानन्दः उक्तवान् आसीत्, संस्कृत एंड प्रेस्टीज गो टुगेदर इन इंडिया, संस्कृतं तथा प्रतिष्ठा मिलित्वा गच्छतः। तादृशं संस्कृतम् इदानीमपि वयं पश्यामः। संस्कृतविषये जनानां श्रद्धा तु न्यूना नास्ति। देशे सर्वत्र जम्मू कश्मीरतः आरभ्य तमिळ्नाडु पर्यन्तं सः तस्य भाषा या कापि वा भवतु, कश्मीरी भाषा भवितुमर्हति, हिंदी भवितुमर्हति, मारवाड़ी भाषा भवितुमर्हति, बंगाली, गुजराती, असमिया, ओडिया, मणिपुरी अथवा दक्षिणे तमिळ्, तेलुगु, मलयाळं, कन्नडं, सर्वत्र तेषां नामानि संस्कृते एव सन्ति। संस्कृतस्य विरोधं कृतवान् करुणानिधि, तस्य नाम करुणानिधि संस्कृते अस्ति। जयललिता विरोधं कृतवती, वैको इति एकः विरोधं कुर्वन् अस्ति, तस्य पूर्णं नाम गोपालस्वामी। संस्कृतस्य विरोधं कृतवान्, द्राविड कळगम् इति संस्थां स्थापितवान्, तस्य नाम रामस्वामी नायकर, रामस्वामी नायकः। संस्कृतं संस्कृतमयं भारतं। षोडश संस्काराः संस्कृतद्वारा भवन्ति। संस्कृतं भारतस्य भाषा, संस्कृतं भारतस्य
ज्ञानस्य भाषा, केवलं संस्काराणां संस्कृतेः भाषा न। भारतस्य प्राचीनग्रन्थाः, आध्यात्मग्रन्थाः, चतुर्वेदाः, पुराणानि, सर्वोपनिषदः, रामायणं, भारतं च, गीता, सद्दर्शनानि च, एतत् सर्वमपि संस्कृते एव। सर्वाणि ग्रन्थाः, सर्वाः ग्रन्थाः संस्कृते एव सन्ति। केवलम् आध्यात्मिकग्रन्थाः इति न, अस्माकं पौराणिकग्रन्थाः, धार्मिकग्रन्थाः, अस्माकं अन्य गणितशास्त्रग्रन्थाः, खगोलशास्त्रग्रन्थाः, योगग्रन्थाः, आयुर्वेदग्रन्थाः, अस्माकं दर्शनग्रन्थाः, अस्माकं काव्यम्, अस्माकं विज्ञानग्रन्थाः, लोहशास्त्रं वा भवतु, लीलावती बीजगणित पुस्तकं वा भवतु, सर्वग्रन्थाः, ग्रन्थराशिः, ज्ञानभण्डारः संस्कृते एव। यदा ग्रन्थानां पाण्डुलिपीनां लेखनं लिपि ज्ञानमपि नासीत्, तस्मिन् समये अपि अपौरुषेयग्रन्था, अपौरुषेय ज्ञानराशिः स्मृतिरूपेण, श्रुतिरूपेण, श्रुतिपरम्परा श्रवणेन तस्य स्मृतिवर्धनं कृत्वा तद् विभिन्न पद्धति द्वारा सहस्रवर्षेभ्यः, युगयुगेभ्यः वेदाः अद्यपर्यन्तं, वेदानाम् इदानीमपि चतुर्णां वेदानां विभिन्नशाखाः, जीवन्तशाखाः दृश्यन्ते। लक्षजनाः वेदाभ्यासं कुर्वन्ति, वेदपाठं कुर्वन्ति। अस्माकं धार्मिकविधयः वेदानां द्वारा भवति। इत्युक्ते एतादृशं संस्कृतं, संस्कृतस्य ह्रासः किमर्थं जातः? ये आक्रमणं कृतवन्तः, अत्र विदेशी आक्रमणकारणेन संस्कृतस्य ह्रासः जातः इति वदन्ति। आम्, एतादृश विश्वविद्यालयानां नाशनं ते कृतवन्तः इति कारणेन देशे प्रति ग्रामे गुरुकुलानि भवन्ति स्म। गुरुकुल शिक्षकानां निर्माणं न्यूनं जातं, गुरुकुलानि गतानि इति। किन्तु सत्वम् एतादृशमस्ति, इदानीमपि सहस्र गुरुकुलानि चलन्ति, इदानीमपि चलन्ति। तत्र सर्वकारस्य अनुदानं नास्ति, राजाश्रयः नास्ति, समाजस्य दुर्लक्ष्यमस्ति, निर्लक्ष्यमस्ति। तदपि भवति चेदपि शतवर्षानन्तरम् इदानीमपि गुरुकुलानि जीवन्तः सन्ति इति तदपि वयं पश्यन्तः स्मः। गुरुकुलानि जीवन्ति सन्ति इति वयं पश्यन्तः स्मः। इत्युक्ते अस्माकं संस्कृतविनाशे तदपि परकीय आक्रमणकारिणः, यवनाः तु विश्वविद्यालयानां नाशनं कृतवन्तः, मठमन्दिराणां नाशनं कृतवन्तः इति एकं। पाश्चात्याः ये आगतवन्तः, आङ्ग्लजनाः, डच्चाः इत्यादि इत्यादि, ते अत्र भारतस्य शिक्षापद्धतिं नाशितवन्तः। विशेषतया आङ्ग्लजनाः तु शासनकेन्द्रितशिक्षापद्धतिम् आनीतवन्तः। तावत्पर्यन्तं कदापि शासनकेन्द्रितशिक्षापद्धतिः भारते नासीत्, किन्तु तदानीतवन्तः। तदापि प्रतिभटनं न जातं। किमर्थं? संस्कृतस्य पृष्ठे सङ्घटनं नासीत्। यद्यपि कोटि जनानां श्रद्धाबिन्दु संस्कृतं, किन्तु संस्कृतानां तत्र प्रतिभटनं न जातं, सङ्घटितप्रतिभटनं। विश्वविद्यालयानां नाशनं कृतवन्तः, नालन्दा विश्वविद्यालयानां नाशः तु भक्तियार् खिल्जी 16 जनैः सह आगत्य सः आक्रमणं कृतवान्। सहस्र जनानां छात्राणां मारणहोमं कृतवान्। तत्र ग्रन्थालयाः, प्राचीनपाण्डुलिपिग्रन्थाः, इदानीं यथा मुद्रितग्रन्थाः न आसन्,
ग्रन्थालयानां ज्वालनं कतिचन मासानाम् अनन्तरम् अपि जायमानम् आसीत् इति न वयम् इतिहासकथां वयं शृण्मः। इत्युक्ते तादृशी दुरवस्था। तत्र 10,000 छात्राः आसन्, ते सङ्घटिताः न आसन्। 16 जनाः सङ्घटिताः आसन्, 10,000 जनाः विसङ्घटिताः आसन्, विघटिताः आसन् इति। सङ्घटनं नासीत् इति कारणेन परकीय आक्रमणं, संस्कृतकेन्द्राणाम् उपरि आक्रमणं यज्जातं तद् वयं रोद्धुम् अवरोद्धुं न शक्तवन्तः। अनन्तरम् आङ्ग्लजनाः ते शासनकेन्द्रितशिक्षापद्धतिं यदा आनीतवन्तः, तदापि संस्कृतस्य पृष्ठे सङ्घटनं नासीत्। जनानां श्रद्धा अस्ति, नामकरणम् अस्ति, संस्काराः अस्ति, प्रदक्षिणनमस्कारः चलति, रामकथा चलति, भागवतग्रन्थानां कथनं चलति, पारायणं चलति, किन्तु संस्कृतस्य पृष्ठे सङ्घटनं नासीत्। सङ्घे शक्ति कलौ युगे सङ्घटनं नासीत् इति कारणेन शिक्षापद्धतिः नष्टा। तत्रापि ते संस्कृतं नाशयितुं न शक्तवन्तः, संस्कृतं न निष्कासितवन्तः। यदि निष्कासयन्ति प्रतिभटनं भवेत् इति चिन्तितवन्तः। तदर्थं न न न संस्कृतं भवेत्, संस्कृतार्थम् अस्माकं शिक्षापद्धत्याम् एकविषयरूपेण संस्कृतं भवतु, विषयरूपेण स्थापितवन्तः। किन्तु संस्कृतमाध्यमेन न पाठनीयम् इति कृतवन्तः। किमर्थं? संस्कृतविषये धारणापरिवर्तनं कृतवन्तः। संस्कृतं क्लिष्टं कठिनं, तदर्थं संस्कृतं हिन्दीमाध्यमेन, संस्कृतं बङ्गमाध्यमेन, उडिया माध्यमेन, कन्नडमाध्यमेन, तमिळ्माध्यमेन सम्पूर्णदेशे कुत्रचित् मराठी, कुत्रचित् गुजराती, कुत्रचित् काश्मीरी, कुत्रचित् मलयाळी, विभिन्नमाध्यमेन संस्कृतस्य पाठनम् आरब्धम्। पश्यन्तु, इत्युक्ते व्याकरण अनुवादपद्धतिम् आनीतवन्तः। तदापि प्रतिभटनं न जातं। न अस्माकं पद्धति सरलसंस्कृत, यथा सर्वभाषाणां श्रवणेन भाषणं, तथा श्रवणं, भाषणं, पठनं, लेखनं, भाषा, एषा 4 सोपानानि भाषाशिक्षणस्य। अन्यभाषा यथा पाठ्यन्ते, इदानीं परकीय आङ्ग्लभाषा सरला इति वदन्ति। किमर्थं? जाक् अण्ड् जिल् वेण्ट् अप् द हिल्, ट्विङ्कल् ट्विङ्कल् लिटिल् स्टार्। तथा संस्कृतमपि पाठयतु, किमर्थं न आगच्छति? किन्तु शिक्षापद्धतिः परिवर्तिता, प्रतिभटनं न जातं। तावदेव न, शिक्षापद्धतिः या आसीत् मुख्यप्रवाहः शिक्षणस्य, ततः संस्कृतं पार्श्वे स्थापितवन्तः। ते उक्तवन्तः, वयं महत्त्वं यच्छन्तः स्मः, संस्कृते विशिष्टग्रन्थाः सन्ति, संस्कृते विशिष्टज्ञानम् अस्ति, तदर्थं पूर्णसमयं संस्कृतं पठन्तु इति ओरियेण्टल् स्कूल्स्, पारम्परिकपाठशालाः इति आरब्धवन्तः आङ्ग्लजनाः एव। तत्र वयम् अनुदानं दद्मः। तस्य पृष्ठे कुहकम् एतदासीत्, संस्कृतं मुख्यप्रवाहतः पृथक् भवेत् इति मेन् स्ट्रीम् तः पृथक् सैड् लैन् कृतवन्तः। किन्तु वयं सङ्घटिताः न आस्म। अस्माकं जनाः चिन्तितवन्तः, ओ अस्माकं हितचिन्तनमेव कुर्वन्ति इति। परिणामतः तदापि सङ्घटनं नासीत्। ओरियेण्टल् स्कूल्स् प्रवाहतः पृथक् गतम्। इदानीमपि वयं पश्यामः, राजस्थाने संस्कृतशिक्षाविभागः इति पृथक् विभागः। परिणामतः संस्कृतम् अन्यत्र यः स्थानं न मिलति, सः संस्कृतं पठितुं गच्छति। इत्युक्ते मुख्यप्रवाहतः पृथक् गतवन्तः। इदानीमपि सङ्घटितप्रयासः नास्ति। वयं पश्यामः,
वारं वारम् एतादृशसमये सङ्घटनं नासीत्। शिक्षाक्षेत्रे 1968 मध्ये कोठारी आयोगः इति शिक्षायां प्रप्रथमं स्वतन्त्रभारते भारते स्वातन्त्र्यं यदा स्वराज्यं वयं यदा प्राप्तवन्तः तदा एकः अवसरः आसीत्। भारतस्य भाषा संस्कृतभाषा, भारतस्य शिक्षा माध्यमं संस्कृतं भवेत्, संस्कृतं सर्वेषां, संस्कृतं सर्वत्र, उच्चनीच भेदभाव निवारणार्थं संस्कृतं, संस्कृतं कदापि एक जाति भाषा न आसीत्, संपूर्ण संस्कृतेः भाषा आसीत्, सर्वभाषाभाषी जनानाम् आसीत्, उच्चनीच भेदभाव निवारणार्थं न आसीत्, स्पृश्यास्पृश्य भेद निवारणस्य सामाजिक समरसतायाः साधनं संस्कृतम् आसीत्। संस्कृतं नाशनीयं, किमर्थम् इत्युक्ते भारतस्य सत्त्वं नाशनीयम्, आध्यात्मं नाशनीयं, भारतीय ज्ञानभण्डारतः भारतीयाः पृथक् नेतव्याः, तदर्थं संस्कृतं नाशनीयम् इति आङ्ग्लजनाः चिन्तितवन्तः। तद् कर्तुं ते यशस्वी जनाः अभवन्। पंडित नेहरू यद्यपि संस्कृतम् इत्युक्ते विशिष्टः ज्ञानभण्डारः, भारतस्य अपूर्वभण्डारः कः इति पृच्छति चेत् तत् संस्कृतम् इति उक्त्वा भारते शिक्षायां संस्कृतं न स्यात् इति कर्तुं तस्य महान् पात्रमस्ति, महान्तं पात्रं सः निरूढवान्। संस्कृतं स्वतंत्र भारते आनेतुम् अवसरः आसीत्, किन्तु तस्मिन् समये सर्वकारेण न आनीतं, संस्कृतार्थं संघटनं न आसीत्, प्रतिभटनं न जातम्। अनन्तरं भारतस्य राज्यांगरचना सभा 1948, तदा राज्यांगरचना सभायां स्वयं डॉक्टर अम्बेडकरः सः उक्तवान्, संस्कृतं भारतस्य राजभाषा भवतु। प्रैवेट् इत्युक्ते कांग्रेस् दलं यदासीत् तेषां चिन्तनं नासीत्, तदर्थं पृथक् संस्कृतं राजभाषा भवितुम् अर्हति वा पश्यामः, न इंग्लिश् भवतु इति वदन्ति स्म, सर्वभारतीयान् इंग्लिश् आयोजयति इत्युक्ते तेषां पदत्राणेन ताडनं यदस्ति, आङ्ग्लभाषा पदत्राणेन ताडनेन सर्वभारतीयाः एकाः भवन्ति इति, तदर्थम् आङ्ग्लभाषा भवतु, न हिंदी भवतु, अन्ते आङ्ग्लम् अपि न हिंदी अपि न संस्कृतं भवतु इति एषः प्रैवेट् रेसोल्यूशन् आनीतवान्। किन्तु जनाः समर्थनम् अधिकाः जनाः न कृतवन्तः। संस्कृतस्य पृष्ठे संघटनं नासीत्। तदा यदि जनान्दोलनम् अभविष्यत्, समर्थकरूपेण देशस्य विभिन्न भागेभ्यः आसन्, 40 जनाः समर्थनं कृतवन्तः। तेषु चेन्नईतः सुब्बाराव इति आसीत्, तस्य मातृभाषा तु तेलुगु आसीत्। टी कृष्णमाचारी तमिळ् मातृभाषी आसीत्। कर्णाटकतः सीएम पूर्णच्च तस्य कर्णाटकतः आसीत्, कन्नडं, तेन सह तस्य मातृभाषा कोडव भाषा, एक ट्रैबल भाषा आसीत्। लक्ष्मीकांत मैत्रा बंगालतः आसीत्। नजीरुद्दीन अहमद असमिया आसीत्, यवनः। एतेषां सर्वेषामपि समर्थनम् अस्ति चेदपि बहुमतं तु तस्य विरुद्धम् आसीत्। हिंदी मातृभाषा जाता, संघटनं नासीत्। तस्मिन् समये प्रतिभटनं, यदि जनजागरणार्थं यदि आन्दोलनम् अभविष्यत्, संस्कृतार्थं संघटनं नासीत्। तदनन्तरं स्वतंत्र भारते अपि वयं पश्यामः, विभिन्न समये यद्यपि अम्बेडकरः तदनन्तरमपि एकम् अमेण्ड्मेण्ट् आनीतवान्, हिंदी भवतु, किन्तु हिंदी अरबी फारसी युक्त हिंदी न, हिंदी तु
संस्कृतनिष्ठ हिंदी भवतु, तदर्थं पारिभाषिक शब्दावली हिंदी शब्दावली भवतु इति निर्णयं कृतवन्तः। अमेण्ड्मेण्ट् आनीतवान्, अमेण्ड्मेण्ट् सर्वे अङ्गीकृतवन्तः। तादृश टेक्निकल टर्मिनालजी कृते पारिभाषिक शब्दावली निर्मिता अस्ति। तत्र कोर्ट इति तस्य शब्दः अदालत् न न्यायालयः इति, इंजीनियर न अभियन्ता, कचेरी न कार्यालयः, ऑफिस न कचेरी न कार्यालयः, एतादृश शब्दाः। तथापि वयम् इदानीमपि पश्यामः कुत्रचित् 18 कचेरी इति वदन्ति, इत्युक्ते अरब्बी शब्दानां प्रयोगः। लोक अदालत् वदामः, अदालत् पुनः अरब्बी फार्सी उपयोगः। इदानीमपि कोर्ट इत्येव इदानीमपि वयं पश्यामः। राजभाषा हिंदी पखवाड़ा मनाया जाता है, इत्युक्ते सत्वं यदासीत् संस्कृतं तद् तस्य पुनरुज्जीवनं, तदर्थं संघटनं न कृतं। यत्र कुत्रापि विश्वे परकीय राज्यं यदा भवति तदा परकीय भाषा भवितुम् अर्हति, किन्तु स्वराज्यं भवति माध्यम भाषा स्वभाषा भवति। किन्तु भारते आङ्ग्लभाषा एव स्वभाषा अभवत्। इस्रेल् मध्ये हीब्रू पुनरुज्जीवनम् 18 शतवर्षानन्तरं हीब्रू केषामपि तेषां मातृभाषा न आसीत्, विश्वे सर्वत्र ते विस्थापिताः आसन्। हीब्रू पुनरुज्जीवनस्य कथां वयं शृण्मः, किन्तु भारते संस्कृतं राजभाषारूपेण वयं न आनीतवन्तः। तावदेव न, विभिन्न आयोगाः निर्मिताः शिक्षायां संस्कृतं भवतु। 1968 मध्ये कोठारी कमीशन, तदा 3 लैंग्वेज पॉलिसी आगतं। तदनन्तरं तदा यदि संघटनम् अभविष्यत् तदा अपि प्रतिभटनम् अभविष्यत्, किन्तु नाभवत्। 3 लैंग्वेज पॉलिसी मध्ये तावत्पर्यन्तं देशे कतिचन भाषाः, 4-5 भाषाः अहं जानामि। मम मातृभाषा कोङ्कणी। कर्नाटके वयं पठामः स्म, अस्माकं मम ज्येष्ठभ्राता यदा पठन् आसीत् तदा तत्र कन्नडभाषा भवति स्म, हिंदी भाषा, संस्कृतम्, आङ्ग्लभाषा, भाषा चतुष्टयम् अस्माकं विद्यालयेषु सर्वे पठन्ति स्म। किन्तु अस्माकं काले कोठारी कमीशन आयोगः आगतः। तस्मिन् समये 3 भाषा सूत्रम् आगतं। कर्नाटके तु कन्नडं, हिंदी, आङ्ग्लभाषा। तमिळ्नाडु मध्ये 2 भाषा हिंदी विरोधी आंदोलनं, डाउन विथ हिंदी इति कृतवन्तः। द्राविड मुन्नेत्र कळगं सर्वकारेण तस्य समर्थनं कृतं, बृहत् आंदोलनं, तेषां संघटितशक्तिः। किन्तु संस्कृतम् आवश्यकम् इति तदापि संघटनं नासीत्। 3भाषासूत्रे संस्कृतं गतम्। उत्तरभारते 3भाषासूत्रे हिंदी मातृभाषी जनाः तत्र हिंदी आङ्ग्लभाषा अनन्यगतिकतया तत्र संस्कृतम् आगतं, किन्तु संस्कृतशिक्षकानां नियुक्तिः न आगता। पुनः संघटनं नास्ति, प्रतिभटनं नास्ति, हिंदी शिक्षकस्य नियुक्तिः नाभवत्, संस्कृतशिक्षकानां नियुक्तिः नाभवत्, हिंदी शिक्षकः संस्कृतं पाठयति। कीदृशी दुरवस्था! संघटनं नास्ति, प्रतिभटनकर्तारः नास्ति। अनन्तरं पुनः गतवर्षेपि वयं पश्यामः, 1986 मध्ये राजीव गांधी सर्वकारः आसीत्। तस्मिन् समये नूतन शिक्षा नीतिः, न्यू एजुकेशन पॉलिसी आगता। तस्मिन् समये संस्कृतम् आनेतुम् अवसरः आसीत्। संस्कृत आयोगः इत्यपि निर्मितः आसीत्। आयोगेन उक्तं, सुप्रीम कोर्ट जड्ज्मेण्ट्स् सन्ति। सुप्रीम कोर्ट तत्र सर्वोच्च न्यायालयस्य निर्णयः अपि आगतः अस्ति। भारतस्य सत्वं संस्कृतं स्यात्, तत्र संस्कृतं शिक्षानीत्यां संस्कृताय योग्यस्थानं दातव्यम् इति। किन्तु पुनः शक्तिः नास्ति, संघटनं नास्ति इति कारणेन संस्कृतं गतम्।
इदमिदानीं वयं पश्यामः गत 2-3 वर्षेषु संघटनं तादृशं दृढं अखिलभारतव्याप्तं बृहत् संघटनं नास्ति इति कारणेन CBSE पाठ्यक्रमे अपि द्विभाषासूत्रमेव चलति 10मपर्यन्तम् 11-12 मध्ये तु एकभाषासूत्रं चलति संस्कृतस्य कृते तृतीयभाषास्थानं यदासीत् तत्र इदानीं कौशलशिक्षणम् इति आगतं पुनः संस्कृतं गतम् एतादृशी दुरवस्था संस्कृतस्य एतस्य कारणेन संस्कृतं गतम् संस्कृतक्षेत्रे संघटननिर्माणं भवतु इति संस्कृतभारती कार्यं यद्यपि प्रारम्भे संस्कृतसम्भाषण आन्दोलनरूपेण आरब्धं किन्तु मन्दं मन्दं वयमपि चिन्तितवन्तः केवलम् एक आन्दोलनकारणेन संस्कृतस्य हितरक्षणं न भवति संस्कृतस्य हितरक्षणं तदा एव भवति यदि संघटितशक्तिः भवति तदर्थं 95तमे वर्षे यद्यपि संस्कृतभारती 81तमे वर्षे आरब्धा संघटननिर्माणकार्यं 95तमे वर्षे संस्कृतभारती नाम्ना आरब्धं तदनन्तरं यद्यपि संघटनम् अस्माकं बहु लघु संघटनं संघटनस्य निर्माणार्थं प्रत्येकं कार्यकर्ता प्रयासं करोति यत्किमपि कार्यं करोति संभाषणशिबिरं चालयति साप्ताहिकमेलनं भवेत् साप्ताहिकमेलनं संघटननिर्माणार्थं सम्पर्कः भवेत् स्पोकन इंग्लिश क्लास चलति तत्र पुनः गत्वा जनसम्पर्कं कुर्वन्ति वा अत्र सम्पर्कः भवेत् इति चिन्तयामः किमर्थं संघटनं भवेत् अत्र संवादः भवेत् चिन्तयामः उपवेशनानि कार्यकर्तॄणाम् उपवेशनं लघुगणः ग्रामे 4 किन्तु तेषाम् उपवेशनं भवेत् इति चिन्तयामि प्रतिसप्ताहम् उपवेशनं मासिकम् उपवेशनं जनपदे मासे एकवारम् उपवेशनं विभागस्य उपवेशनं मासत्रये एकवारं प्रान्तस्य उपवेशनं वर्षे प्रान्तगणस्य उपवेशनं प्रति मासे एकवारं प्रान्तस्य सर्वकार्यकर्तॄणाम् उपवेशनं वर्षे 2 वारं समीक्षा योजना गोष्ठी क्षेत्रस्तरे उपवेशनम् अखिलभारत उपवेशनं वर्षे 2 वारं बृहत् गणेषु लघुगणेषु अखिलभारत कार्यगणस्य इतोपि 4 वारम् एतत् सर्वम् उपवेशनानि किमर्थम् इत्युक्ते संघटनार्थं मिलित्वा चिन्तनं मिलित्वा निर्णयः तत्र भिन्न भिन्न मतानि भवितुम् अर्हन्ति किन्तु कार्यविषये वयं सर्वे मिलित्वा कुर्मः एवं एकं मनः भवेत् इति तथा कृत्वा संघटननिर्माणं लघुप्रमाणेन वयं आरब्धवन्तः इति कारणेन तस्य परिणामतः वयं पश्यामः देशे इदानीं संस्कृतभारती कार्यं देशे सर्वत्र सर्वराज्येषु अस्ति 600 जनपदेषु अस्ति 8 सामान्यतया उप-5,000 स्थानेषु अस्ति विश्वस्य 24 देशेषु अस्ति विश्वस्य 39 देशेषु वयं संस्कृत संभाषण शिबिराणि चालितवन्तः संपूर्ण देशे धनिकानां मध्ये निर्धनानां मध्ये सुशिक्षितानां मध्ये निरक्षराणां मध्ये नगरेषु ग्रामेषु वनवासी क्षेत्रेषु एवं संस्कृत कार्यं विश्वे सर्वत्र देशे सर्वत्र वर्धमानम् अस्ति इति कारणेन 2001 मध्ये वयं संस्कृत वर्षस्य आचरणं वयं कारयितुं शक्तवन्तः गुजरात् मध्ये 10मकक्षा पर्यन्तं संस्कृतम् आगतम् एवं विभिन्न पॉजिटिव परिवर्तनानि भावात्मक परिवर्तनानि वयम् आनीतवन्तः देशे विभिन्न राज्येषु संस्कृत माध्यमेन संस्कृत पाठनस्य वयं पद्धतिं वयम् आनीतवन्तः
संस्कृत क्षेत्रे सरल संस्कृत संभाषणं वयं जनप्रियं कृतवन्तः संघटन निर्माण कारणेन। इदानीं वयं पश्यन्तः स्मः संस्कृत साहित्य क्षेत्रे 20 देशेषु 1,00,000 जनाः संभाषण सन्देशस्य ग्राहकाः अभवन्। संघटन कारणेन एतद् अभवत्। संस्कृत विश्व संस्कृत पुस्तक मेलां वयं कृतवन्तः। संस्कृताय डिमाण्ड् अस्ति इति आग्रहः अस्ति इति दर्शयितुं वयं कृतवन्तः। 4,00,000 जनाः आगताः। 3 कोटि रूप्यकाणां पुस्तक विक्रयणं जातं। संस्कृत क्षेत्रे सरल संस्कृतेन लेखकाः भवन्तु तदर्थं वयं लेखक अनुवादक कार्यशालाः देशे सर्वत्र वयं चालितवन्तः। विश्व तत्र अखिल भारत संस्कृत साहित्योत्सव संस्कृत लिटरेचर फेस्टिवल स्वतंत्र भारतस्य इतिहासे वयं तत् कृतवन्तः संघटन कारणेन। संस्कृत विश्वविद्यालयाः, ओरिएंटल रिसर्च इंस्टिट्यूट्स, संस्कृत अकाडेमी, संस्कृत बोर्ड्स एतत् सर्वम् अपि पृथक् पृथक् आसन्। वयं सर्वे मिलित्वा विश्व संस्कृत पुस्तक मेला, संस्कृत साहित्योत्सव इत्यादि संघटन कारणेन एतत् सर्वं जायमानम् अस्ति। इदानीम् अपि वयं पश्यामः संघटनम् अस्ति इति कारणेन राष्ट्रीय संस्कृत संस्थाने तु अनौपचारिक शिक्षणं भवतु इति देशे सहस्र केन्द्रेषु अनौपचारिक शिक्षण केन्द्राणि आरब्धानि। तद् वयं कृतवन्तः। इत्युक्ते संघटनम् अस्ति चेत् योजना सर्वकारस्य, किन्तु तस्य क्रियान्वयने संघटनम् आसीत् इति कारणेन सर्वत्र क्रियान्वयनं जातं। संस्कृत दिनाचरणम् इति, संस्कृत सप्ताहाचरणं, संस्कृत वर्षस्य आचरणम्, इदानीं केन्द्रीय विश्वविद्यालय तयस्य घोषणा। एवं देशे संस्कृत क्षेत्रे संघटनम् अस्ति चेत् वयं साधयितुं शक्नुमः। इदानीन्तन नूतनम् उदाहरणं वदामि। यदा लॉकडाउन घोषितं कोरोना समये गत 50 वर्षेभ्यः संस्कृत वार्ता ऑल इंडिया रेडियो मध्ये निरन्तरं दिवसे 2 वारम् आगच्छति स्म, किन्तु वर्ष प्रतिपदातः संस्कृत वार्ता स्थगिता। वार्तावल्ली नरेंद्र मोदी सर्वकारेण इदानीं 5 वर्ष पूर्वम् आरब्धा आसीत्। वार्तावल्ली स्थगिता। एतस्य विरुद्धं संस्कृतज्ञाः प्रतिदिनं संस्कृतज्ञाः अन्यजनाः अपि संस्कृतवार्तां शृण्वन्ति, किन्तु स्थगिता इति सर्वे मौनेन उपविष्टवन्तः। किन्तु संघटनेन चिन्तितं, देशे विभिन्न प्रान्तेभ्यः वयं सूचितवन्तः, अनुक्षणं प्रतिभटना पत्राणि गतानि, ईमेल्स् गतानि इति कारणेन 5 दिनाभ्यन्तरे संस्कृत वार्ता पुनरारब्धा। संघटनम् अस्ति चेत् परिवर्तनम् आनेतुं शक्नुमः। इदानीं लघु संघटनरूपेण वयं स्मः। यदि अस्माकं संघटनं विभिन्न ग्रामेषु भविष्यति, इदानीं 5,000 स्थानेषु स्मः। देशे तु 40,000 ग्रामाः सन्ति। इदानीं वयं 600 जनपदेषु स्मः। 740 जनपदानि सन्ति। तत्र सर्वत्र अस्माकं कार्यं भवति चेत्, सर्व विकासखण्डेषु अस्माकं संघटनं भवति चेत्, एकस्मिन् विकासखण्डे सर्व ग्राम पंचायत मध्ये भवति चेत्, एकस्मिन् ग्राम पंचायत मध्ये सर्वग्रामेषु, एक ग्राम पंचायत मध्ये सर्वग्रामेषु, महानगरे, बृहत् महानगरे वयं तत्र 5 लाख जनसंख्या एकः भागः जनपदम् इति चिन्तयामः। तत्र एकैक नगरम्, 1 लाख जनसंख्या एक नगरम् इति विचिन्त्य
एकैकनगरे अपि कार्यं भवेत्। 1,00,000 जनसङ्ख्यायाः नगरे 10,000 जनसङ्ख्या एकैकवसतिः अपि कार्ययुक्ता भवेत्, यत्र 4-5 जनानां कार्यकर्तॄणां गणः भवेत्। तथा वयं कार्यं कुर्मः चेत् वयं यत्र स्मः तत्र एव तस्मिन् नगरे सर्ववसतिषु भवेत् इति एकनगरे कुर्मः, सर्वनगरेषु न, एकनगरे भवेत् सङ्घटनम् इति चिन्तयतु। एकं नगरं दृष्ट्वा अन्ये अपि कापि कुर्वन्ति, तद्रूपं भवितुम् इच्छन्ति। एतादृशं लघु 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 सङ्घटनस्य लघु माडेल्स् वयं निर्माणं कुर्मः। एतादृशकार्यस्थानानि यदि भवन्ति, यत्र कार्यं नास्ति तत्र सम्पर्कं कृत्वा तत्र वर्षे एकं शिबिरं चालयामः, वर्षे एकं संस्कृतसप्ताहसमये एकं कार्यक्रमं कुर्मः, तत्र विद्यालये किमपि सरलसंस्कृतपरीक्षां कुर्मः, किमपि एकां स्पर्धां प्रतियोगितां कुर्मः, तत्रापि नूतनग्रामे पार्श्वग्रामे अपि किञ्चित् कार्यं यदा भवति तत्र सम्पर्के आगच्छन्ति, तान् योजयित्वा सङ्घटनम्। एवं यदि कुर्मः सङ्घटनं निर्मितं भवति। समानलक्ष्यं स्वीकृत्य विशिष्टया कार्यपद्धत्या वैचारिकसिद्धान्तस्य अधिष्ठाने धनपदकीर्त्यादि आकाङ्क्षाः विना सम्भूय कार्यं कुर्वतां समर्पितधनसमयचित्तानाम् अनुशासितानां चरित्रसम्पन्नानां कार्यकर्तॄणां गणः रचना स्नेहबन्धः च सङ्घटनम्। संस्कृतभारती एतादृशसङ्घटनस्य निर्माणं कुर्वती अस्ति। एतादृशानां समर्पितकार्यकर्तॄणां चरित्रसम्पन्नानाम् अनुशासितानां समर्पितधनसमयचित्तानां गणः रचना स्नेहबन्धं रचयामः, सङ्घटनस्य निर्माणं कुर्मः। अन्येषां प्रतिस्पर्धिरूपेण न। संस्कृतार्थं बहूनि सङ्घटनानि कार्यं कुर्वन्ति, व्यक्तिगतरूपेण अपि बहवः कार्यं कुर्वन्ति। संस्कृतविश्वविद्यालयाः सन्ति, केन्द्रीयविश्वविद्यालयाः अपि जाताः सन्ति, संस्कृतविभागाः सन्ति, विद्यालयेषु संस्कृतमस्ति, CBSE अन्यत्र सर्वत्र संस्कृत अनुरागी जनाः तु सम्पूर्णभारतीयाः सन्ति। तादृशानां सर्वेषां हृदये संस्कृतश्रद्धा अपि अस्ति। एतद् श्रद्धा बलेन, यथा इदानीं कोरोना समये अपि वयं पश्यामः, गृहे गृहे सुभाषितं। कोऽपि एकः ग्रामीणः सामान्यशिक्षकः गोवातः कोङ्कणप्रान्ततः एकः सामान्यकार्यकर्ता, सः सुभाषितस्य पोस्टर् निर्मीय तस्य आडियो तत्र योजयित्वा अभ्यासः कथं करणीयः इति स्थापितवान्। 25,000 गृहेषु इदानीं सुभाषिताभ्यासः आरब्धः। एवम् एकैककथाद्वारा गच्छामः अस्ति, किन्तु तेषां पर्यन्तं तावत् पर्यन्तं गमनं, तेषां योजनम् अस्माकं कार्यं। संस्कृतभारत्याः प्रत्येकं कार्यकर्तुः मम कार्यम् इति विचिन्त्य सङ्घटननिर्माणार्थं वयं कटिबद्धाः भवेम। पठनं पाठनम् अस्माकं कार्यं, तत् अस्माकं कार्यक्रमः। तद्वारा वयं सङ्घटनस्य निर्माणं कुर्मः। वदतु संस्कृतं, जयतु भारतं। संस्कृतभारतं, संस्कृतार्थं सङ्घटनं निर्माणार्थं संस्कृतभारतं, संस्कृतभारतं समर्थभारतं। वन्दे संस्कृतभारतं, वन्दे संस्कृतमातरम्।